कपूष हिरण्यगर्भा मरीच्यादित्य सवितर्क भास्करेभ्यो नमः। श्रीमन्नशेष जगदेक महाप्रदीप सच्चेतनाप्रद जगद्धित कृत प्रताप तेजस्वरूप करजाल विमृष्ट पाप मित्रान्वहं मम विभो कुरु सुप्रभातम्। ऐश्वर्यमीश दिश पावकरूप वह्ने ज्ञानं च देहि परमेश्वर रूप शम्भो मोक्षं प्रयच्छ च जनार्दन रूप विष्णो नीरोगतां दिश रवे कुरु सुप्रभातम्। स्रष्टाखिलस्य जगतश्चतुराननस्त्वम् भर्ता च लोकनिवहस्य हरिस्त्वमेव हर्तासि भूतविततेर्विषमेक्षणस्त्वम् सूर्यत्रिमूर्तिमय मे कुरु सुप्रभातम्। प्रातः प्रभाच्छुरितपूर्वनगाग्रसानो रम्येन्दिरासदनशोभन दिव्यभानो सायं प्रभाभिरविपूरितचित्रभानो भानो सुधीड्य सततं कुरु सुप्रभातम्। धर्मात्मनां सुविदुषां समनुग्रहाय दुष्टात्मनां कुजनुषां च विनिग्रहाय कारुण्यवर्षण विधावनवग्रहाय शक्तो ग्रहेश खलनः कुरु सुप्रभातम्। पौरस्य भूधरतटीतिलगायमाना चूडामणेम्बरतलस्य च दिग्विधूट्याः कर्णावतंस गगनाञ्चितराजहंस पूषन् सुतोषकरणः कुरु सुप्रभातम्। उद्बोधयस्य नुदिनं वनमम्बुजानां त्वं सन्दधासि युगलिश्च रथाङ्गनाम्नां प्रीणासि जन्मिनयनानि हिरण्यगर्भा लोकोपकारपरणः कुरु सुप्रभातम्। मृद्नातिरोगनिवहोपघनं नितान्तम् क्लिश्नातिषड्रिपुगणो निशमन्तरङ्गम् तान् भस्मसात् कुरु मरीचिगणैर्मरीचे भक्तौघरक्षणरुचे कुरु सुप्रभातम्। येषां पराञ्चिकिलखान्यतृणत्स्वयम्भू स्वां वह्निपिण्डमतुलं खलु मन्वते जानन्ति योगिनि वहाः पुरुषं परं त्वाम् आदित्य सत्यघननः कुरु सुप्रभातम्। भर्गोऽस्य धीमहि च तत्सवितुर्वरेण्यम् देवस्य चोदयसि यस्त्वमिमा धियो नः सुषेहि वाञ्छितफलं समुपाश्रितानां तेजो निधान सवितः कुरु सुप्रभातम्। सम्पर्कमात्र परिशोषित भक्तपाप पुत्रद्वयी विहितकर्कशतापहारिन् भ्रान्तस्य मर्कटशिशोः सुफलायितार्क तर्कातिदूरमहिमन् कुरु सुप्रभातम्। यान्याञ्जनाननुजिगृक्षसि पासितांस्तान् तेषां धियां पथि शुभे परिचोदनेन हार्दं तमोहरसि पापमपाकरोषि मा
मां पाहि भास्कर विभो कुरु सुप्रभातम् ध्येयः सुवर्णमय आपृणखादिरण्यश्मश्रूर्हिरण्यमय केशयुतोऽब्जनेत्रः पापापहो निज सुमण्डलमध्यवर्ती साक्षी त्वमेव भगवन् कुरु सुप्रभातम् उद्यन्मरीचिचय रञ्जितपूर्वसिन्धो नानारुजार्जितजनावनलोकबन्धो रोगादिहेतुकृमिजालविनाशकाङ्घ्रे कोऽन्योऽभिषङ्गमरवे कुरु सुप्रभातम् दृष्टैव यन्तु अरुणस्य शुभां प्रभां ताम् नक्तं चराः सपदि दिक्षु विदिक्षु लीनाः अन्ये जनाश्च नितरां तव दर्शनोत्काः लोकैकलोचन विभो कुरु सुप्रभातम् पञ्चेन्द्रियाणि च धियः करणानि पञ्च कर्मेन्द्रियाणि च मनोजनिमद्गणस्य त्वं देव जीवयसि रोगमपाकरोषि सर्वान् समेधयसि नः कुरु सुप्रभातम् उद्यन्महाभुवनमित्रमहास्त्वमध्य रोहन् दिशं सुरगणाध्युषितामुदीचीम् हृद्रोगमाशु हरिमाणमपाकुरुष्व नीरोगतां तनुहि मे कुरु सुप्रभातम् कालोर्यखण्डवपुरेश गतागतैस्तम् मासत्तु वत्सरमुखैर्विभिनत्सि भेदैः सर्वानुदंश परिवर्त्य करोषि नित्य नूत्नं चराचर जगत् कुरु सुप्रभातम् शर्म प्रधा किल जगज्जन कर्म साक्षिन् वर्मायितांशु गणपञ्चरकाश्रितानाम् धर्मात्मरक्षण चण प्रणवादिदेव रोगौघनाशन रवे कुरु सुप्रभातम् शक्तिं हि येषु निददास्य विचिन्त्य शक्ते लोकोत्तरां स्थितिमिहाप्नुवते तुलां ते तामेव येभ्य उपसंहारसीशते स्युर्निः सारजीवनविधाः कुरु सुप्रभातम् रोगान् प्रशामयसि देवधिनोषिकायम् चित्तं प्रसादयसि शान्तियुतिं तनोषि पापं धुनोषि परमं विगुणोषि तत्त्वम् ब्राह्मी स्थितिं दिशसि नः कुरु सुप्रभातम् यद्वत्तमोऽनुदति ते प्रथमांशुवातः येधांसि भस्म कुरुते च यथाग्निघातः ज्ञानं तथैव कुरुते किल कर्म भस्म तद्धेहि कर्म दहनं कुरु सुप्रभातम् मुक्तेषु वद्व्रजसि भास्कर नैमिषार्धे द्वाविंशतिं किल शतान्यपि योजनानाम् त्वामेधनेयमुपयातु ततोऽपि शीघ्रम् उल्लाघयाशु भगवन् कुरु सुप्रभातम् या देवता अपि हि नीच जनप्रयुक्ताः क्षुद्रागदान् बहुविधान् जनयन्ति देहे एतत् कियत्तव रुजां हरणं त्रिमूर्ते रुद्रोगमाशु हर मे कुरु सुप्रभातम् दोषं मदीय हृदये नयने च दोषं श्रुतौ क्वचि च दोषमधाविनश्यम्
जैवं च कर्म करणादिगतं च दोषम् संलोषयस्व किरणैः कुरु सुप्रभातम् धर्मार्थकामचयनप्रतिबन्धहेतून् कालक्रमेण विकरीकृत सर्वधातून् एकादशेन्द्रियगशक्तिविनाशयातून् पूषन् प्रशामय गदान् कुरु सुप्रभातम् रक्ताम्बराञ्चितसुरक्तसुमाग्र्यमाला रक्ताब्जविस्तरकभक्तजनानुरक्त आरक्तकान्तिसुतनोवररक्तभूष रक्तान्तलोचन घृणे कुरु सुप्रभातम् वाताश्मरीगलमहोदरता प्रमेहान् अशोभगन्धररुजे ग्रहणीं निकोचम् त्वग्रोगजालमितरांश्च निहंसि रोगान् तिग्मांशुभिर्ग्रहपते कुरु सुप्रभातम् चित्रांशुजालपिहितात्मवपुर्गदासि शङ्खारिभूषितचतुर्भुज पद्मनेत्र केयूरहारमुकुटाधिसुभूष सूर्य नारायणव्यय विभो कुरु सुप्रभातम् भद्रं च कर्णयुगलैः शृणुयामदेव पश्येम भद्रमनिशं नयनैर्यजत्राः अङ्गैस्थिरैस्तनुभिरेव चतुष्टुवांसः आयुर्व्यशेम सुखदम् कुरु सुप्रभातम् येभ्यः प्रसीदति सहस्रमरीचिमाली तेभ्यः सदैव कुरुते ननु सुप्रभातम् नक्तं दिवा सकलजीवितमप्यमीषाम् पूर्णं भवेदतुलशान्ति समृद्धिपूर्णम् ध्यायेत् सूर्यमनन्तकोटिकिरणं तेजोमयं भास्करम् भक्तानामभयप्रदं दिनकरं ज्योतिर्मयं शङ्करम् आदित्यं जगदीशमच्युतमजं त्रैलोक्यचूडामणिम् भक्ताभीष्टवरप्रदं दिनमणिं मार्ताण्डमाद्यं शुभम् कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः जन्म मृत्युजरा व्याधि संसार भयनाशनः ब्रह्मस्वरूप उदये मध्याह्ने तु महेश्वरः अस्तकाले स्वयं विष्णुः त्रयीमूर्तिर्दिवाकरः एकचक्ररथो यस्य दिव्यः कनकभूषितः सोऽयं भवतु न प्रीतः पद्महस्तो दिवाकरः पद्महस्तः परज्योतिः परेशाय नमो नमः अण्डयोनिर्महासाक्षी आदित्याय नमो नमः धर्ममूर्तिर्दयामूर्तिर्सत्त्वमूर्तिर्नमो नमः सकलेशाय सूर्याय क्षान्तेशाय नमो नमः क्षयापस्मारगुल्मादिदुर्दोषव्याधिनाशनम् सर्वज्वरहरं चैव क्षुक्षिरोगनिवारणम् एतत् स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परम् सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम् सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्।